तो अभी संकल्प करेंगे। तो सबके हाथ में अक्षत दिया है, हाथ में राइट हैंड में रखना है आपके, है ना, राइट हैंड में रखिएगा। संकल्प में दो विभाग है, हम अपने नाम और अपने गोत्र के साथ अपना नाम, अपना भगवान को आइडेंटिटी देते हैं, मैं कौन हूँ, किस गोत्र से हूँ, किस नक्षत्र में, किस युग में, किस मनवंतर में बैठ करके हम लोग यज्ञ कर रहे हैं। और दूसरा है अपनी इच्छाएं। Give the calendar, calendar. जो कुछ भी अपनी इच्छाएं हैं वो भगवान के सामने हम प्रकट करेंगे, उसको बोलते हैं संकल्प। आपको आपका नाम और आपका गोत्र पूछा जाएगा, नाम और गोत्र बताना है। जिनको गोत्र पता नहीं है वो कश्यप गोत्र नाम से प्रार्थना करेंगे, ठीक है। वैसे तो आज भी 11th day है, मतलब आज भी एकादशी है, लेकिन फॉलो करेंगे कल, ठीक है ना। एकादशी है लेकिन कल का जो है वो एकादशी है, अन्नदा एकादशी। हरि ओम। श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञया प्रवर्तमानस्य आद्य ब्राह्मणो द्वितीय परार्धे विष्णुपदे श्री श्वेतवाराह कल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथम चरणे भरतवर्षे भरतखंडे जम्बूद्वीपे दण्डकारण्य देशे गोदावर्याः दक्षिणे तीरे भूमंडले श्रीगालत्रे ग्रामे शालिवाहनशके शोभन नाम संवत्सरे दक्षिणायणे वर्षा ऋतौ निजश्रावणमासे कृष्णपक्षे एकादशी तिथौ रविवारान्वितायां पुनर्वसु शुभपुण्य नक्षत्रे एवं गुण विशेषण विशिष्टायाम शुभपुण्यतिथौ परम पूज्य राधानाथ स्वामी महाराज अच्युत गोत्र नामः एवं समस्त वैष्णव भक्त वृंद प्रार्थनार्थे नित्य वैष्णव होमम एवं नरसिंह होमम वयं करिष्ये। सब लोग अपना अपना नाम और गोत्र बताएंगे। आज का प्रातः नित्य वैष्णव होम वो स्पॉन्सर किया है श्रीमान शेष नारायण दांडेकर प्रभु अच्युत गोत्र नाम, श्रीमान अनिल गेई प्रभु एंड फैमिली कश्यप गोत्र नाम, श्रीमान शुकप्रिय प्रभु एंड फैमिली अच्युत गोत्र नाम, श्रीमान प्रमोद कुमार प्रभु एंड फैमिली कश्यप गोत्र नाम, श्रीमान ईश गुप्ता प्रभु एंड फैमिली मंगल गोत्र नाम, श्रीमान अश्विन पुरोहित प्रभु एंड फैमिली अच्युत गोत्र नाम, श्रीमान जितू पुरोहित प्रभु, श्रीमान जितू सोलंकी प्रभु एंड फैमिली कश्यप गोत्र नाम, श्रीमान स्वरूप दामोदर प्रभु एंड फैमिली अच्युत गोत्र नाम, श्रीमती माधव प्रिया माता जी in the loving memory of late Shri Trivikram Prabhu, M S Radhika Nayak Mata ji Kashyap गोत्र नाम, श्रीमती लीला माता जी वशिष्ठ गोत्र नाम, डॉक्टर प्रतीक संजय होदर, डॉक्टर यशवी संजय होदर, संजय दामा होदर, वर्षा संजय होदर अच्युत गोत्र नाम। तो अभी आप लोग अपना अपना नाम और गोत्र बताएंगे, आपके लिए भी प्रार्थना करेंगे। Your name please. माता जी आपका नाम, केवल नाम बताइएगा और गोत्र बताइए, ठीक है। योगिता माता जी कश्यप गोत्र नाम, हेमंत कश्यप गोत्र नाम, हिंदू माता जी वशिष्ठ गोत्र, इंदु माता जी वशिष्ठ गोत्र नाम। नाम नहीं सुनाने में। बिमलेश माता जी कश्यप गोत्र नाम, मुरलीधर चरण प्रभु अच्युत गोत्र नाम, सखी चरण देवी माता जी अच्युत गोत्र नाम, कुशल कृष्णदास प्रभु अच्युत गोत्र नाम, भाग्यश्री माता जी कश्यप गोत्र नाम, राधेश कश्यप गोत्र नाम, ब्रजेश कश्यप गोत्र नाम। आपका नाम? हाँ, हरीश गोत्र कश्यप गोत्र नाम। आपका नाम? अरे शर्माइए थोड़ा, ऊंचे से ऊंचे स्वर में बोलिए, अपना नाम बोल रहे हैं भगवान के सामने। तनिष कश्यप गोत्र नाम, प्रमिला कश्यप गोत्र नाम, स्वाति माता जी कश्यप गोत्र नाम, हाँ उज्ज्वला कीर्ति माता जी अच्युत गोत्र नाम, आपका नाम बताइए। सविता माता जी, वशिष्ठ गोत्र नाम। राधिका माता जी, कौशल गोत्र नाम। I am not able to hear the. Manjusha Mata ji, Atri गोत्र नाम। शेषराव, अत्री गोत्र नाम। ललित प्रभुजी, वशिष्ठ गोत्र नाम। वर्षा माताजी, कश्यप गोत्र नाम। आदिती माताजी, कश्यप गोत्र नाम। सुनीता माताजी, गर्ग गोत्र नाम। दिव्य राधा देवी माताजी, अच्युत गोत्र नाम। लोकेश्वर कृष्णदास, अच्युत गोत्र नाम। सिंदल कुमार प्रभु, विष्णु गोत्र नाम। Your name? Udit Prabhu, Dhaumya गोत्र नाम। शालिनी गोत्र, धौम्य गोत्र नाम। पूजा माताजी, वशिष्ठ गोत्र नाम। पंकज प्रभु, वशिष्ठ गोत्र नाम। शांताबाई माताजी, अभिमान गोत्र नाम। विवेक प्रभु, कौशल कौशल गोत्र नाम। माया माताजी, वशिष्ठ गोत्र नाम। प्रणाली माताजी, कश्यप गोत्र नाम। ध्येय, वशिष्ठ गोत्र नाम। कश्यप गोत्र नाम। You name? Paresh Prabhu, Kashyap गोत्र नाम। हा, सुचंद्र प्रभु, सुचंद्र प्रभु, अच्युत गोत्र नाम। किशोर प्रभु, कश्यप गोत्र नाम। तो यहाँ पर श्रीमन नारायण अग्नि के रूप में प्रकट है। इनके श्री चरण कमलों में आप सभी के लिए प्रार्थना करते हैं। सबको दीर्घायु, उत्तम प्रकृति, सुख समृद्धि शांति एवं श्री श्री राधा वृंदावन बिहारी श्री गौरांग महाप्रभु के श्री दिव्य चरण कमलों की सेवा एवं भक्ति प्राप्त हो। अभी हम प्रार्थना रखने जा रहे हैं भगवान के चरणों में मंत्रों के रूप में, तो सब लोग मेरे पीछे आप लोग दोहराइएगा, ठीक है? मेरी आवाज सबको आ रही है? लेकिन आपकी आवाज बिल्कुल नहीं आ रही मेरे को, बिल्कुल शर्मा रहे हैं या क्या हो रहा है? दब दब की आवाज आ रही है, बहुत ठंडी ज्यादा है। फैन लगाओ क्या? नहीं, बारिश चल रही नहीं, आवाज थोड़े ऊंचे स्वर में। भगवान के सामने जाएंगे तो है ना। द्रौपदी द्रौपदी मैया ने कैसे सिखाया आपने को, आप है ना पूरे हृदय से ऊंचे स्वर में जब गोविंद गोविंद पुकारेंगे तब गोविंद भाग के आते हैं, राइट? तो ऊंचे स्वर में थोड़ा बोलिएगा सब लोग, प्रार्थना बोलिए मेरे पीछे। मम मम आत्मनः आत्मनः श्रुति स्मृति पुराणोक्त पुराणोक्त फल प्राप्त्यर्थ फलप्राप्त्यर्थ अस्माकं अस्माकं सर्वेषां सर्वेषां सहकुटुंबानां सहकुटुम्बानां सहपरिवाराणां सहपरिवाराणां क्षेम क्षेम स्थैर्य स्थैर्य विजय विजय अभय अभय आयुर आयुर आरोग्य आरोग्य ऐश्वर्य ऐश्वर्य कृष्ण भक्ति आदि वृद्ध्यर्थम शांत्यर्थम पुष्ट्यर्थम तुष्ट्यर्थम समस्त मंगला वाप्त्यर्थम समस्त दुरितोप शांत्यर्थम समस्त अभ्युदयार्थम च इष्टकाम संसिद्ध्यर्थम कल्पोक्त फलवाप्त्यर्थम मम इह जन्मनि जन्म जन्मांतरे च सहकुटुंबस्य क्षेम स्थित्या आयुर आरोग्य ऐश्वर्यादि वृद्धि सर्वकाम सर्वकाम विहितम श्री श्री राधा वृंदावन बिहारी श्री गौरांग महाप्रभु श्री श्री राधा गोपीनाथ ललिता विशाखा देवी श्री श्री राधा मदन मोहन ललिता देवी श्री गिरि गोवर्धन श्रील प्रभुपाद प्रीत्यर्थे नित्य वैष्णव होमम एवं नरसिंह होमम वयं करिष्ये। ओम तद्विष्णो परमं पदं सदा पश्यन्ति सूरयः दिवि चक्षु आददं तद्विप्रासो विपन्यवो जागृवांशस समिन्दते विष्णोर्यत्परमं पदम्। ओम शांती शांती शांति। हाथ में जो अक्षत है वो बिना सोचे जमीन पर छोड़ दीजिएगा। ये भूमि देवी है, वो साक्षात लक्ष्मी देवी है, इसका आशीर्वाद प्राप्त करेंगे। इसको भूमि जप कहते हैं। दोनों हाथ जमीन को स्पर्श करिएगा, ध्यान करेंगे लक्ष्मी देवी के चरणों में स्पर्श किया है और उनको प्रार्थना करनी चाहिए उनके कृपा के लिए। सब लोग मेरे पीछे आप प्रार्थना बोलिएगा। ओम इदं भूमेर भजामहे इदं भद्रं सुमंगलम परा सपत्नान् बाधस्व अन्येषां विन्दते धनम नमस्करोमि। अग्नि सन्मुखीकरण यानी श्रीमन नारायण यहाँ पर अग्नि के रूप में प्रकट है, इनका सम्मान करेंगे जिसको सन्मुखीकरण कहते हैं। आप लोग केवल हाथ जोड़िएगा, मैं मंत्र बोलता हूँ। ओम एको हि देवः प्रदिशो न सर्वः पूर्वः जातः सौ गर्भे अन्तः स एव जातः सज्जनिष्यमानः प्रत्यञ्जनास्तिष्ठति सर्वतोमुखम् नमस्करोमि एष पुष्पांजलि। आज जो संस्कार यानी पवित्र कुशाग्रास को अग्नि को समर्पित करेंगे। ये कुशाग्रास जो है भगवान के एक अवतार है वराह देव, उनके बालों से निर्माण हुआ है। इसको चंद्र ग्रहण में, सूर्य ग्रहण में इसको धान में, पानी में, अन्न में रखते ताकि घर परिवार पवित्र रहे। इसको अग्नि को ओम पवित्रेस्तो वैष्णव्यो ओम विष्णोर्मनसा भूतेस्तः ओम देवो वः सवितोत्पुनातु अच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा। श्रुव संस्कार यानी घी को अग्नि में पवित्र करेंगे। ओम तद् विष्णु परमं पदं सदा पश्यन्ति सूरयः दिवि चक्षु आततं तद्विप्रासो विपन्यव जागृवांश समिन्धते विष्णोर्यत् परमं पदम्। ओम शांति शांति शांति। इसको उदकांजलि सेक कहते हैं, यानी हम तो यज्ञ में बैठे, हम तो लाभान्वित होंगे ही, लेकिन अनेक देवताएं आकर इसमें भाग लेते हैं, उन देवताओं का सम्मान करेंगे। ओम अनंत अनुमन्यस्व ओम अच्युत अनुमन्यस्व ओम सरस्वते अनुमन्यस्व ओम प्रभु अनिरुद्ध प्रसुव यज्ञं प्रसुव यज्ञपतिं भगाय पातः सर्वभूतेस्तः केतभो केतन पुनातु वाकीशः वाचं नः स्वदतु स्वाहा। महाव्याति होम। ओम भूर स्वाहा इदं विष्णवेदं नमः। ओम भुव स्वाहा इदं अच्युतायदं नमः। ओम स्व स्वाहा इदं नारायणायदं नमः। ओम भूर्भुव स्व स्वाहा इदं अनंताय इदं नमः। अभी भगवान श्रीमन नारायण की प्रसन्नता के लिए पहले पुरुष सूक्त होम करेंगे, उसके पश्चात विशेष होम है नरसिंह होम और बाद में मंगलाचरण होम। सबको दो दो कप दिया है, नहीं दिया है बोल रहे, किसी को मिला नहीं, सबको मिला है दो दो कप, ठीक है। तो भरा हुआ कप अपने दाएं तरफ होना चाहिए, खाली कप अपने बाएं तरफ होना चाहिए, ध्यान में रखिएगा। दाया बाया कर दो, भरा हुआ कप अपने दाईं तरफ, खाली कप अपने बाएं तरफ। मैं घी का आहुति अर्पण करूंगा, मैं बोलूंगा स्वाहा। स्वाहा शब्द का अर्थ है, ध्यान नहीं देंगे कुछ नहीं मालूम पड़ेगा। स्वाहा शब्द का अर्थ है भगवान अभी मैं प्रेम से और भक्ति से जो आपको आहुति अर्पण करने जा रहा हूं, आप उसका स्वीकार करें, उसको बोलते हैं स्वाहा। तो मैं घी का आहुति अर्पण करूंगा, मैं बोलूंगा स्वाहा। मेरे पश्चात आप लोग ये धेनु मुद्रा से, धेनु मुद्रा, धेनु, हाँ परफेक्ट, धेनु मुद्रा से थोड़ा थोड़ा धान उठाएंगे, कप में डालेंगे और क्या बोलेंगे, स्वाहा। स्वाहा बोलेंगे तो श्रीमन नारायण जिनको अभी हम आहुति अर्पण करने जा रहे हैं, प्रेम से उसको स्वीकार करते हैं, है ना। मेरी आवाज सबको आ रही है ना? आ रहे, आ रहे। हाँ, तो आपकी आवाज दब दब के आ रही है, ठंडी बहुत ज्यादा है ना। तो हाँ हाँ उसी में डालना है, खाली नीचे नहीं डालना है। वो एम्प्टी कप इसके लिए दिया है कि उसको स्वाहा करके उसमें डालना है। और प्रार्थना है, पार्टिसिपेंट बहुत ज्यादा है, थोड़ा थोड़ा डालिएगा, बराबर है। पुरुष सूक्त होम करना है, नरसिंह होम करना है, मंगलाचरण और पूर्णाहुति, चार चार बार आहुतियां करनी है। थोड़ा थोड़ा लीजिएगा और जो भी बचेगा अपने हाथों से आप लोग इसमें अर्पण करने और ये अंतिम में, ठीक है। तो थोड़ा थोड़ा लीजिएगा। पुरुष सूक्त होमा, और सब लोग साथ में स्वाहा बोलेंगे ऊंचे स्वर में, ठीक है ना। हरि ओम। सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम्। स्वाहा। इदं कृष्णाय इदं न मम। ॐ पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषानः यदन्येनातिरोहति। स्वाहा। इदं कृष्णाय इदं न मम। ॐ एतावानस्य महिमा अतो जायागंस्य पुरुषः पादोस्य विश्वभूतानि त्रिपादस्यामृतं दिवि। स्वाहा। इदं कृष्णाय इदं न मम। ॐ त्रिपादूर्ध्व उदैत्पुरुषः पादोस्येह भवत् पुनः ततो विश्वन् व्यक्रामत शासनानशनेऽभि। स्वाहा। इदं कृष्णाय इदं न मम। ॐ तस्मात् वीराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः। इदं कृष्णाय इदं न मम। ॐ यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासिदाज्यं ग्रीष्म इद्म शरद्धविः। स्वाहा। इदं कृष्णाय इदं न मम। ॐ सप्तास्यासन् परिधयः त्रिसप्त समेधकृताः देवा यज्ञं तन्वाना अवध्नन् पुरुषं पशुम्। स्वाहा। इदं कृष्णाय इदं न मम। ॐ तञ्यज्ञं बर्हिषि प्रोक्षन्न पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारुषयश्च ये। स्वाहा। इदं कृष्णाय इदं न मम। ॐ तस्मात् यज्ञात् सर्वभूतः संभृतं पृषदाज्यं पशुगंस्तां शक्रे वायव्यान्न आरण्यान् ग्राम्याश्च ये। स्वाहा। इदं कृष्णाय इदं न मम। ॐ तस्मात् यज्ञात् सर्वभूतः रुचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् यजुस्तस्मात् जायत। स्वाहा। इदं कृष्णाय इदं न मम। ॐ तस्मादश्व अजायन्त ये केचो भयादतः गावो जग्निरे तस्मात् तस्माज्जाता अजावयः। इदं कृष्णाय इदं न मम। ॐ यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन्न मुखं किमस्य कौ बाहु कावुरूपादावुच्येते। स्वाहा। इदं कृष्णाय इदं न मम। ॐ ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः उरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत। स्वाहा। इदं कृष्णाय इदं न मम। ॐ चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्राश्चाग्निश्च प्राणाद्वायोरजायत। स्वाहा। इदं कृष्णाय इदं न मम। ॐ नाभ्य आसीदन्तरिक्षं शीर्ष्णौ द्यौ समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकागुमकल्पयन्न। स्वाहा। इदं कृष्णाय इदं न मम। ॐ वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन यदास्ते। स्वाहा। इदं कृष्णाय इदं न मम। ॐ धाता पुरस्ताद् यमुदा जहार शक्र प्रविद्वान् प्रदिशश्च तस्त्रः तमेव विद्वान् अमृतम् इह भवति नान्यः पन्थाय नाय विद्यते। इदं कृष्णाय इदं न मम। ॐ यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हन्नाकं महिमानं सचन्ते यत्र पूर्वे साध्या सन्ति देवाः। स्वाहा। इदं कृष्णाय इदं न मम। रुक जाइए महावीर, रुक जाइए। ओम भूर स्वाहा इदं विष्णु इदं न मम। ओम भुव स्वाहा इदम् अच्युता इदं न मम। ओम स्व स्वाहा इदं नारायण इदं न मम। ओम भूर्भुव स्व स्वाहा इदम् अनंताय इदं न मम। वो गिरा दिया था कल उसने। श्रीमन नारायण की प्रसन्नता के लिए पुरुष सूक्त होम किया। अभी विशेष होम करने जा रहे हैं जिसका नाम है नरसिंह होम। नाम सुना है? नरसिंह देव खंबे से प्रकट हुए थे प्रहलाद महाराज की रक्षा के लिए। तो नरसिंह देव के चरण कमलों में प्रार्थना करते हुए कि भगवान जिस प्रकार आपने अपनी कृपा प्रहलाद महाराज को प्रदान की, हम भी आपकी कृपा के अभिलाषी है। आपकी विशेष कृपा दृष्टि हम पर बनी रहे और हमारे भक्ति मार्ग के सारे विघ्न बाधाएं दूर हो जाए। तो हम तो यहाँ पर बैठे, हम तो लाभान्वित होंगे ही, लेकिन दूर है जो अपने माता पिता, भाई बहन, पुत्र परिवार, मित्र परिवार किसी कारणवश यहाँ पर नहीं पहुंच पाए हैं और हमें ऐसा लगता है कि भगवान की कृपा उनको भी मिलनी चाहिए, तो उनको भी स्मरण करिए, उनके लिए भी प्रार्थना करते हुए नरसिंह देव के आनंद के लिए 11 आहुति अर्पण करेंगे ऊंचे स्वर में स्वाहा बोलते हुए। सर्व विघ्न विनाशक श्री लक्ष्मी नरसिंह देव भगवान की जय। नरसिंह होम। ॐ ह्रीं श्रौं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। इदं लक्ष्मी नरसिंहाय इदं न मम। ॐ ह्रीं श्रौं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। इदं लक्ष्मी नरसिंहाय इदं न मम। ॐ ह्रीं श्रौं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। इदं लक्ष्मी नरसिंहाय इदं न मम। ॐ ह्रीं श्रौं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। इदं लक्ष्मी नरसिंहाय इदं न मम। ॐ ह्रीं श्रौं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। इदं लक्ष्मी नरसिंहाय इदं न मम। ॐ ह्रीं श्रौं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। स्वाहा। इदं लक्ष्मी नरसिंहाय इदं न मम। ॐ ह्रीं श्रौं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। स्वाहा। इदं लक्ष्मी नरसिंहाय इदं न मम। ॐ ह्रीं श्रौं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। स्वाहा। इदं लक्ष्मी नरसिंहाय इदं न मम। ॐ ह्रीं श्रौं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। स्वाहा। इदं लक्ष्मी नरसिंहाय इदं न मम। ॐ ह्रीं श्रौं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। इदं लक्ष्मी नरसिंहाय इदं न मम। ॐ ह्रीं श्रौं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। स्वाहा। इदं लक्ष्मी नरसिंहाय इदं न मम। इधर बैठिए, तो यहाँ बैठिए, उधर गीले में मत बैठिए। सर्व विघ्न विनाशक श्री लक्ष्मी नरसिंह देव भगवान की जय। सेंधिल प्रभु, आपने जो स्वाहा किया इसमें डाल दीजिए, दे दीजिए इसमें। महाव्याधि होम। ॐ भूर्स्वाहा इदं विष्णवेदं नमः। ॐ भुवः स्वाहा इदमच्युता इदं नमः। ॐ स्वस्वाहा इदं नारायणा इदं नमः। ॐ भूर्भुवः स्वस्वाहा इदम् अनंताय इदं नमः। सारे वेदों का, शास्त्रों का, आप बैठिए, आप बैठिए, आपको सब आपके पास आ जाएगा, आप खाली बैठिए, सब आपके पास आ जाएगा, आप बैठ जाइए। सारे वेदों का, शास्त्रों का, उपनिषदों का जो भी ज्ञान हम यहाँ पर प्राप्त करते हैं वो भगवान श्री विष्णु से गुरु शिष्य परंपरा में हमको ज्ञान प्राप्त होता है। अभी मंगलाचरण होम करने जा रहे हैं, उन सारे परंपराओं का आहुति अर्पण करेंगे और सारे परंपराओं का आशीर्वाद प्राप्त करेंगे, जिसको मंगलाचरण होम कहते हैं। आप लोग आहुति अर्पण करेंगे और क्या बोलेंगे? कुछ नहीं बोलेंगे। क्या बोलेंगे? अभी भी आवाज नहीं आ रही किसी की। डर क्यों रहे? हाँ, भगवान यहाँ श्रीमन नारायण यहाँ पर साक्षात प्रकट है, उनके आनंद के लिए सब लोग यज्ञ कर रहे हैं। थोड़े आवाज आने दीजिए हृदय में। आवाज नहीं। सर्व विघ्न विनाशक श्री लक्ष्मी नरसिंह देव भगवान की। देखो 80 साल का उम्र है, देखो आवाज देखो 16 साल की उम्र है जैसे, है ना? फिर ऐसे आवाज आने खड़खड़ाहट एकदम। भगवान प्रसन्न हो। मंगलाचरण होम। ॐ अज्ञानातिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। इदं गुरवे इदं न मम। ॐ श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूप कदा मह्यं ददाति स्वपदान्तिकम्। इदं रूपाय इदं न मम। ॐ वन्देऽहं श्रीगुरो श्रीयुतापदकमलं श्रीगुरून् वैष्णवांश्च श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधा कृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश्च। इदं गुरु गौरांग राधा कृष्ण सर्व वैष्णव तत्वेभ्यो इदं न मम। ॐ नम ॐ विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते राधानाथ स्वामिनिति नामिने स्वामी। इदं दीक्षा गुरवे इदं न मम। ॐ नम ॐ विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदान्त स्वामिन् इति नामिने। इदं संस्थापकाचार्य इदं न मम। ॐ नमस्ते सरस्वते दिव्ये गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। इदं संस्थापकाचार्य इदं न मम। ॐ नम ॐ विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति सिद्धान्त सरस्वती इति नामिने। इदं परं गुरवे इदं न मम। ॐ श्रीवार्षभानवी देवी दायिताय कृपाब्दये कृष्ण संबंध विज्ञान दायिने प्रभवे नमः। इदं परं गुरवे इदं न मम। ॐ माधुर्योज्ज्वल प्रेमाढ्य श्री रूपानुग भक्तिद श्री गौर करुणा शक्ति विग्रहाय नमोऽस्तु ते। इदं परं गुरवे इदं न मम। ॐ नमस्ते गौरवाणी श्रीमूर्तये दीनतारिणे रूपानुग विरुद्धाप सिद्धांत ध्वान्तहारिणे। इदं परं गुरवे इदं न मम। ॐ नमो गौरकिशोराय साक्षात् वैराग्यमूर्तये विप्रलम्बर साम्बोधे पादाम्बुजाय ते नमः। इदं परापर गुरवे इदं न मम। ॐ नमो भक्ति विनोदाय सच्चिदानंद नामिने गौरशक्ति स्वरूपाय रूपानुगवराय ते स्वाहा। इदं महागुरवे इदं न मम। ॐ गौराविर्भाव भूमिस्थं निर्दिष्टा सज्जन प्रियः वैष्णव सार्वभौम श्री जगन्नाथाय ते नमः। इदं परमेष्टि गुरवे इदं न मम। ॐ वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। इदं सर्व वैष्णवेभ्यो इदं न मम। ॐ नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरद्विषे नमः। इदं गौराय इदं न मम। ॐ पञ्चतत्त्वात्मकं कृष्णं भक्तरूपस्वरूपकं भक्तावतारं भक्ताख्यं नमामि भक्तशक्तिकं स्वाहा। इदं पञ्चतत्त्वा इदं न मम। ॐ हे कृष्ण करुणा सिन्धु दीनबन्धो जगत्पते गोपेश गोपिका कान्त राधा कान्त नमोऽस्तु ते। इदं कृष्णाय इदं न मम। ॐ जयतां सुरतौ पङ्गौ मम मन्दमतिर्गति मत्सर्वस्वपदाम्भोजौ राधा मदन मोहनौ। इदं सम्बन्धादिदेव मदन मोहना इदं न मम। ॐ दिव्यवृन्दारण्य कल्पद्रुमादः श्रीमद्रत्नाकार सिंहासनस्थौ श्रीमद् राधा श्रील गोविन्द देवो प्रेष्ठालिभिः सेव्यमानौ स्मरामि। इदमभिद्यादिदेव गोविन्दा इदं न मम। ॐ श्रीमान् रासरसारम्भी वंशीवटतटस्थित कर्षण वेणु स्वनिर्गोपी गोपीनाथ श्रेयस्तु नः। इदं प्रयोजनादिदेव गोपीनाथ इदं न मम। ॐ तप्त काञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। इदं राधिका इदं न मम। ॐ जय श्री कृष्ण चैतन्य प्रभो नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। इदं पंचतत्त्वाय इदं न मम। ॐ हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे स्वाहा। इदं राधा कृष्णाभ्याम इदं न मम। श्री श्री राधा वृंदावन बिहारी भगवान की जय। आपने जो स्वाहा किया वो देते जाइएगा। ओम भूर स्वाहा इदं विष्णुविदं न मम। ओम भुव स्वाहा इदं अच्युता इदं न मम। ओम स्व स्वाहा इदं नारायणा इदं न मम। ओम भूर्भुव स्व स्वाहा इदं अनंताय इदं न मम। अग्नि पर्युषण। ओम प्रभो अनिरुद्ध प्रसुव यज्ञं प्रसुव यज्ञपतिं भगाय पातः सर्वभूते सह केतभो केतन पुनातु वाक् ईशः वाचं नः स्वदतु स्वाहा। ओम अनंत अन्वमंस्तः ओम अच्युत अन्वमंस्तः ओम सरस्वते अन्वमंस्तः। दर्भज्युतिका होम। ओम अक्तं रिहाणाभ्यन्तु वयः। ओम अक्तं रिहाणाभ्यन्तु वयः। ओम अक्तं रिहाणाभ्यन्तु वयः। ओम अक्तं रिहाणाभ्यन्तु वयः। ओम भो वैष्णवानामधिपति विष्णुः रुद्रः चन्ति चरो वृषाः पशुनस्माकं मां हिंसिः एतदस्तु हुतं तव स्वाहा। श्री श्री राधा गोपीनाथ ललिता विशाखा देवी की जय। तो अभी पूर्णाहुति करेंगे। पूर्णाहुति से पहले भगवान को भोग धरेंगे, ठीक है। भोग जब तक चलता है 2 मिनट के लिए भगवान के आनंद के लिए सब लोग साथ में हरे कृष्ण महामंत्र का कीर्तन करेंगे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्णा कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा हरे राम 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 हरे हरे। कंटिन्यू। हरे कृष्णा हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। अभी अपने पास जो धान बचा है 3 बार आहुति अर्पण करके उसको फिनिश करना है, ठीक है। 3 बार एक साथ में नहीं डालना है, 3 बार आहुति अर्पण करके फिनिश करना है उसको, पूर्ण होगा। हाँ, ठीक है, पहले पूर्णाहुति तो होने दो, बाद में करेंगे वो, आपको आगे बढ़ के। पूर्णाहुति। ओम पूर्णहोमं यशसे विष्णवे जुहोमि योऽस्मै विष्णवे जुहोति स वरम् अस्मै ददाति विष्णोः वरं वृणे यशसा भामि लोको स्वाहा। इदं कृष्णाय इदं न मम। Second time. ओम नमो ब्राह्मण्य देवाय गोब्राह्मण हिताय च जगद्हिताय कृष्णाय गोविंदाय नमो नमः। स्वाहा। इदं कृष्णाय इदं न मम। अभी जो भी बचा है अपने राइट हैंड में ले लो, जो भी बचा है अपने राइट हैंड में लीजिए और स्वाहा कर दीजिए। राइट हैंड में, राइट हैंड में ले लो सब, पूरा नहीं जाएगा उसके हाथ में, छोटा हाथ है, थोड़ा आप ले लीजिए, थोड़ा उसको दे दीजिए। ओम पूर्णमद पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। स्वाहा। इदं कृष्णाय इदं नमः। श्री श्री राधा वृंदावन विहारी भगवान की जय। श्री गौरांग महाप्रभु की जय। जगद्गुरु श्रील प्रभुपाद की जय। दोनों कप साथ में रखिए, साथ में रखिए दोनों कप। अभी उसके साथ कुछ नहीं करना है। अभी भोगार्पण होगा, भोगार्पण के साथ में केवल आपको स्वाहा बोलना है, ठीक है? भोगार्पण करेंगे, स्वाहा करेंगे। एष पुष्पांजलि स्वाहा। ये भगवान के वस्त्र हैं। इदं वस्त्रं स्वाहा, एष धूपः स्वाहा, इदं नैवेद्यं स्वाहा, इदं नैवेद्यं स्वाहा, इदं नैवेद्यं स्वाहा, इदं नैवेद्यं स्वाहा, इदं मधुरं स्वाहा, इदं मधुरं स्वाहा, इदं मधुरं स्वाहा, इदं फलं स्वाहा, इदं मधुरं स्वाहा, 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 स्वाहा। इदं कृष्णाय, इदं न मम। पृथ्वी, जल, अग्नि, वायु, आकाश, सारे जो एलिमेंट्स हैं, उनको अभी अर्घ्य अर्पण करेंगे, जिसको शांति दान कहते हैं, शांति दान कहते हैं। अभी शांति दान करेंगे। शांति दान। ॐ द्यौ शान्तिरन्तरिक्षं शान्तिः, पृथ्वी शान्तिरापः शान्तिः, वायुः शान्तिर्तेजः शान्तिः, औषधय शान्तिर्लोकः शान्तिः, ब्राह्मण शान्तिर्वैष्णवः शान्तिः, शान्तिरस्तु धृतिरस्तु। ॐ शान्ति शान्ति शान्तिः। ओम अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यः स्मरेत पुण्डरीकाक्षं स बाह्याभ्यन्तर शुचि। श्री विष्णु, श्री विष्णु, श्री विष्णु। ओम अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यः स्मरेत पुण्डरीकाक्षं स बाह्याभ्यन्तर शुचि। श्री विष्णु, श्री विष्णु, श्री विष्णु। आपका हमारा आज का यज्ञ है, वो संपन्न हुआ है। अभी कार्य बचा है, वो है प्रार्थना। ये आछिद्र वाचन प्रार्थना है। इस प्रार्थना का अर्थ इस प्रकार है कि भगवान, यथामति यथाशक्ति हमने आपकी सेवा करने का प्रयत्न किया है। इसमें अगर कुछ दोष रह गए हो, उन दोषों का निवारण करे और आपकी कृपा दृष्टि हम पर बनी रहे। दोष निवारण मंत्र। सब लोग हाथ जोड़िएगा और मेरे पीछे सब लोग ये प्रार्थना बोलिए भगवान के चरणों में। कृपा करके मेरे पीछे दोहराइए। ओम अंगहीनम क्रियाहीनम विधिहीनम च यद्भवेत् अस्तु तत्सर्वम् आछिद्रम कृष्ण कार्ष्ण प्रसादतः यत्किंचित् वैगुण्यं जातं तद्दोष प्रशमनाय श्रीकृष्ण स्मरणं करोमि। ॐ हरे कृष्णा हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे रामा हरे रामा राम राम हरे हरे। श्री श्री राधा वृंदावन बिहारी भगवान की जय। श्री गौरांग महाप्रभु की जय। श्री श्री राधा गोपीनाथ ललिता विशाखा देवी की जय। श्री गिरिराज गोवर्धन की जय। ब्रजभूमि श्री वृंदावन धाम की जय। अनंत कोटि वैष्णव वृंद की जय। जगद्गुरु श्रील प्रभुपाद की जय। जय जय श्री राधे। श्याम। धन्यवाद। आप सब यहाँ पर पधारे और बड़े उत्साह, बड़ा प्रेम, भक्ति से आपने सब इसमें भाग लिया है। आप सबका बहुत बहुत धन्यवाद और आशा करता हूँ सबको आज का यज्ञ अच्छा लगा होगा। किसी को अच्छा नहीं लगा? बोल ही नहीं रहे। कब से मैं अकेला ही बोले जा रहा हूँ, अकेला ही बोले जा रहा हूँ, अकेला ही कोई बात करने को तैयार नहीं। क्या है ये? अच्छा लगा। यही आनंद आपको घर पे प्राप्त करना है तो ये नित्य होम है, रोज करते हैं, लेकिन शनिवार और रविवार के दिन फेसबुक पे लाइव होता है। अभी सब लोग फेसबुक में बैठे हैं आप, है ना? आप अगर घर पे जाओ, फेसबुक अगर खोलो, उसका लिंक है ISKCON GEV Govardhan eco village. आप खोलेंगे तो लिंक खुल जाएगी। आप ये 6 और 7 बजे का बीच का जो यज्ञ है आप घर पे बैठकर भी देख सकते हैं। स्टैंडर्ड टाइम है 6 to 7, right? और हम लोग जब प्रार्थना करते हैं, है ना, संकल्प करते हैं, उस समय में किसी का बर्थडे है, किसी का एनिवर्सरी है, किसी का और कुछ है, कोई इश्यू हो सकता है, तो संकल्प में वहीं से अगर प्रार्थना करेंगे सिंसियरली तो आपकी प्रार्थना फलित हो जाती है। ठीक है? तो अभी विशेष सूचना है, ये जो कुंड जो है भगवान का मुख है और हम लोग अब अपने हाथों से भगवान को अपनी आहुति अर्पण करने जा रहे हैं। ये कप जो है इसके अंदर नहीं डालना है और जो भी हम अभी आहुति अर्पण करने जा रहे हैं, क्या करेंगे, अपने राइट हैंड में लेके पूरा का पूरा एक ही साथ में और यूं करके ऐसे बीचों बीच छोड़ना है। और प्रयत्न करिएगा कि ये कुंड के बाहर, मुख, भगवान के मुख के बाहर अपनी एक बक ग्रेन जो है ना बाहर नहीं जाना चाहिए, एक भी जो दाना जो है उसके बाहर नहीं जाना चाहिए। ऐसा लेकर के बराबर बीचों बीच छोड़ना है। हरे कृष्ण महामंत्र का कीर्तन करते हो। सब लोग उठिए, आइए आगे। और कप जो है ना वो सब यहाँ पर मेरे को जमा कर दीजिएगा, कप है ना। फिर बाद में फूल लेंगे हाथ में, 3 बार परिक्रमा करेंगे, भगवान के चरणों में उधर फूल अर्पित करेंगे और दर्शन के लिए चलेंगे प्रसाद लेके। हरे कृष्णा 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 हरे हरे, हरे रामा राम राम हरे। फेंकिए मत, फेंकिए मत, किसी को खिला, भगवान को फेंकना नहीं। मैंने बोला यूं करके बराबर छोड़ना है इसके अंदर। हरे कृष्णा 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 हरे हरे, हरे रामा राम। फूल दीजिए, फूल सबको, थोड़ा थोड़ा फूल दीजिए सबको। हरे कृष्णा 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 हरे हरे, हरे रामा राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे रामा राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे रामा राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे रामा राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे रामा राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे रामा राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे रामा राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे रामा राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे रामा राम राम हरे हरे, हरे कृष्णा। अरे इधर नहीं, उधर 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 फूल, उधर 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 उधर। हरे रामा राम राम हरे हरे, हरे कृष्णा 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 हरे हरे, हरे रामा राम राम हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा।